सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकेसरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सप्तमस्य दशकस्य द्वितीयः श्लोकः। सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वं जगतां पते तप तप इत्येवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणाम्। पदच्छेदः सः अयम् विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खलु अनवाप्य विश्वविषयं चिन्ताकुलः तस्थिवान् तावत् त्वं जगतां पते तप तप इति एवं हि वैहायसीं वाणीम् एनम् अशिश्रवः श्रुतिसुखां कुर्वन् तपः प्रेरणाम्। अन्वयः। सः अयं विश्वविसर्गदत्तहृदयः सन् स्वयं सम्पश्यमानः विश्वविषयं बोधं खलु अनवाप्य चिन्ताकुलः तस्थिवान्। हे जगतां पते तावत् त्वं तपः प्रेरणां कुर्वन् तप तप इत्येवं श्रुतिसुखां वैहायसीं वाणीम् एनम् अशिश्रवः। अथ धातुः ब्रह्मदेवस्य कृत्यमाह। जननानन्तरं धाता किं कृतवानिति उच्यते। सः अयं सः इत्यनेन शास्त्रविदः यं हिरण्यगर्भं शंसन्ति इत्यादि उक्तस्य परामर्शः। प्रथमे श्लोके यं हिरण्यगर्भं शंसन्ति सः धाता अत्र परामृश्यते। सः अयं धाता ब्रह्मदेवः विश्वविसर्गदत्तहृदयः सन् विश्वेषां सर्वेषां विसर्गः सृष्टिः तत्र दत्तं हृदयं यस्य सः विश्वेषां चराचराणां सर्वचराचराणां विसर्गे गुणवैषम्यात् विविधेषु सर्गेषु विविधासु सृष्टिषु दत्तहृदयः आमग्नः सृष्टिचेष्टायाम् उत्साही सन् इति भावः। अत एव स्वयं सम्पश्यमानः स्वयं जिज्ञासमानः स्वयं विचारयन् विश्वविषयं बोधं खलु अनवाप्य विश्वविषयं जगद्विषयकं बोधं ज्ञानं किमाश्रयं किं वा कीदृक् वा अहं सृजामि इति अजानन् अस्य विश्वस्य आश्रयः कः इदं विश्वं कीदृशम् इत्यादि विषये निश्चयम् इति यावत् बोधं खलु खलु इति प्रसिद्धौ बोधं खलु अनवाप्य अप्राप्य अत एव चिन्ताकुलः तस्थिवान् चिन्तया आकुलः विचार विवशः किमधिकरणं किं स्वरूपं जगत् अहं सृजामि इति पर्याकुलः सन् तस्थिवान् तस्थौ स्थितवान् स्था धातोः लिटः वसुश्च इति वसु प्रत्ययान्तः शब्दः तस्थिवान्। हे जगतां पते लोकानां पते लोकोत्पत्ति स्थितिलय कुशल सर्वेषां चतुर्दशानां लोकानामपि उत्पत्ति स्थितिलय कारणभूत हे लोकनाथ
तावत् तदा यावत् स्थितवान् तस्मिन् अवसरे चिन्ताकुलः सन् यावत् अस्थिवान् तदा त्वम् एनम् अशिश्रवः त्वम् एतं धातारं श्रावितवान् त्वं धातारं कां श्रावितवान् वाणीम् अशिश्रवः कीदृशीं वाणीम् अशिश्रवः पश्यामः तावत् त्वं तपः प्रेरणां कुर्वन् तप तप इत्येवं श्रुतिसुखां वैहायसीं वाणीम् एनम् अशिश्रवः तावत् त्वं तपः प्रेरणां कुर्वन् तपसि प्रेरणां तपश्चर्यायां प्रवर्तनां कुर्वन् तपसि प्रेरणात्मकं विधिं कुर्वन् तप तप इत्येवं त्वं तपः चर इति एतच्च भगवतः वाण्याः अनुकरणम् इति बोध्यम् द्विरुक्तिश्च प्रेरणातिशयत्व द्योतिका प्रेरणरूपत्वात् प्रेरणासन्दर्भे द्विवारं वदामः खलु गच्छ गच्छ करोतु करोतु एवं द्विरुक्तिः प्रेरणातिशयत्व द्योतिका अस्ति तप तप इत्येवं श्रुतिसुखां भगवदुक्तत्वेन वेदसदृशीं किञ्च श्रवणेन्द्रियसुखजनिकां श्रोत्रानन्ददायिनीं श्रवणमधुरां भगवतः वाण्याः मनोहरत्वम् अनेन सूचयति श्रुतिसुखां पुनः वैहायसीं विहायसि भवाम् आकाशे भवाम् विहायसि आकाशे अभिव्यक्ताम् अदर्शितशरीरां तादृशीं वाणीं वाचं वचनम् एनम् एतं धातारं ब्रह्माणम् अशिश्रवः त्वं श्रावितवान् असि शृणोतेः निजन्तात् लुङ्लकारे परस्मैपदे मध्यमपुरुष एकवचनं रूपम् त्वम् अशिश्रवः त्वम् एनं धातारम् अशिश्रवः त्वम् एनं धातारं वाणीम् अशिश्रवः कीदृशीं वाणीं श्रुतिसुखां वैहायसीं वाणीम् एनम् अशिश्रवः श्रावितवान् किं कुर्वन् तपः प्रेरणां कुर्वन् तप तप इत्येवं श्रुतिसुखां वैहायसीं वाणीं श्रावितवान् अत्र सन्दर्भः प्राकृतप्रलयानन्तरं ब्रह्मकल्पः स्थावराणि जङ्गमानि च सर्वाणि वस्तूनि स्रष्टुं धातुः इच्छा आसीत् परन्तु स्रष्टुं प्रलयात् पूर्वं किं किम् आसीत् इति ज्ञातव्यं भवति किं किं स्रष्टव्यं कथं स्रष्टव्यम् इति सर्वं चिन्तयन्नपि ज्ञानं न प्राप्तवान् प्रष्टुं कोऽपि तत्र न आसीत् एवं चिन्ताविष्टः सन् यदा उपविष्टवान् तदा तप तप इति वाणी श्रुता सा भगवतः वाणी आसीत् भगवान् तप तप इति वाणी धातारं श्रावितवान् तपसा एव पूर्वजन्म ज्ञानं भवति इति तेन सूच्यते भागवते द्वितीये स्कन्धे नवमे अध्याये किमुक्तमिति पश्यामः श्लोकः स आदिदेवो जगतां परो गुरुः स्वधिक्ष्ण्यमास्थाय सिसृक्षयैक्षत तां न अध्यगच्छदृशमत्र सम्मतां प्रपञ्चनिर्माणविधिर्यया भवेत् जगतां परः गुरुः आदिदेवः सः ब्रह्मदेवः स्वधिक्ष्ण्यं स्वस्थानम् आस्थाय सिसृक्षया स्रष्टुम् इच्छया ऐक्षत चिन्तनं कृतवान् तथापि
यया प्रपञ्चनिर्माणविधिः भवेत् अत्र सम्मतां योग्यां तां दृशं प्रज्ञानं न अध्यगच्छत् न ज्ञातवान् अग्रे स चिन्तयेन् द्वयक्षरमेकदाम्भस्युपाशृणोद्विर्गदितं वचो विभुः स्पर्शेषु यत् षोडशमेकविंशं निष्किञ्चनानां नृप यद्धनं विदुः सः विभुः धाता चिन्तयन् एकदा द्विर्गदितं द्विरुक्तं द्वयक्षरं वचः अम्भसि जले उपाशृणोत् श्रुतवान् हे नृप स्पर्शेषु यत् षोडशम् एकविंशं किं श्रुतवान् इति वर्गीयव्यञ्जनानां नामान्तरमस्ति स्पर्शाः इति तु स्पर्शेषु यत् षोडशं यत् स्पर्शेषु षोडशम् अक्षरं तत् किं क ख एवं गणनं कुर्मः चेत् षोडशं त भवति पुनः एकविंशं किं प त प तप तप इति तत्पदं निष्किञ्चनानां दरिद्राणां सर्वसन्न्यस्तानां धनं विदुः सर्वं त्यक्त्वा तपः ये कुर्वन्ति ते तपोधनाः इति ज्ञायन्ते खलु अस्तु आचार्यैः उक्तं श्लोकसारमपि पठामः सोऽयं धाता सर्वचराचराणां विविधासु सृष्टिषु आमग्नः अत एव जिज्ञासमानः सन् जगद्विषयकं ज्ञानम् अनवाप्य अत एव विचारविवशः तस्थौ तदा भगवान् विष्णुः तपसे प्रेरणां कुर्वन् तप तप इत्येवम् आकाशवाणीम् एनं धातारं श्रावितवान् इति सारः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पते तप तप इत्येवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणाम् ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं धन्यवादः